लक्ष्मीनारायणं नत्वा पूर्णबोधान् गुरूनपि कुर्मः श्रीकृष्णगीतायाः भाष्याद्युक्तार्थसंग्रहम्। श्रीगुरुभ्यो नमः। पूज्यान् गुरून् सश्रद्धं प्रणिपत्य अन्यानपि विद्वत्तल्लजान् नमस्कृत्य द्वादशाध्याये यत् प्रमेयं भाष्यकारैः निरूपितमस्ति तत् किञ्चिदत्र विव्रियते। यद्यपि अत्र षट्कत्रयं पूर्वषट्कं मध्यमषट्कम् उत्तरषट्कम् इति, तत्र पूर्वषट्के तु भक्तियोगः निरूपितः। एतैरपि निरूपितः। इदानीं भक्तियोगशब्दस्य तत्र परमात्मनि भक्तिः एवं तस्य उपासना, तदेव भक्तियोगशब्देन तदेव परमात्मनि भक्तिः। भक्तिर्नाम माहात्म्यज्ञानपूर्वस्तु सुदृढः सर्वतोदिकः स्नेहः एव भक्तिः इति उच्यते। एतत्तु परमात्मनि तादृशस्नेहः एव भक्तिशब्देन अभिधीयते। एवं तद् उपासनं नाम ध्यानम् उपासनाशब्देन उच्यते। इदमेव विस्तृतं निरूपितं एतावता। इदानीम् उपसंह्रियते। अत्र उपसंहारवेलायां पुनः काचित् जिज्ञासा नाम वेदादेव जिज्ञासा उत्पन्ना। यद्यपि परमात्मनः उपासनायां सत्यामेव मोक्षः इति एतावता उक्तम्, परन्तु परमात्मनः उपासनायां यथा मोक्षो भवति, शाक्ताः इदानीं दुर्गाम् उपासन्ते, श्रियम् उपासन्ते। तत् श्रियाः अपि उपासनायां कुतो न मोक्षः? तत्र सन्देहस्य बीजम् इदं। श्रियं वसान अमृतत्वमायन् इति श्रीसूक्ते अमृतत्वमायन् इति अस्ति। अतः देव्याः उपासनेनापि अमृतत्वं लभ्यते, मोक्षः लभ्यते। तमिळ् भाषायाम् अन्ते किञ्चित् वदामि, मम तथा न शक्यते। तर्हि परन्तु अन्येपि देवताः सन्ति खलु। रुद्रः अस्ति, इन्द्रः अस्ति, सूर्यः, नवग्रहाः, बहवः देवताः सन्ति। तत्र पूर्वमेव तेन कृष्णेन अभिहितम्, अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि इति तत्र पूर्वं सप्तमाध्याये एव तत्र निराकरणं कृतं। तत्र तेषां सर्वेषां यत् उपासनेन यत् फलं लभ्यते तत् नश्यति इति कृत्वा तत्र तेषामपि नाशः अस्ति इति कृत्वा, ये उपास्यमूर्तेः अपि नाशः अस्ति इति कृत्वा फलमपि तादृशमेव लभ्यते। इयं लक्ष्म्याः तथा नास्ति, इयं नित्या, नाम तस्याः नाशः नास्ति। लक्ष्मीनारायणयोः तथा स्थितिरस्ति। अतः तस्याः उपासनेन तु नित्यमेव फलं लभ्यते। यथा परमात्मनः उपासनेन नित्यं फलं मोक्षः लभ्यते, तद्वत् लभ्यते खलु इति शङ्का तु आयाति। अतः भगवदुपासनायाः आधिक्यमस्ति इति उपपादनम् अस्मिन् अध्याये क्रियते इति द्वादशाध्याये अन्तर्भावसङ्गतिरस्ति। अन्तिमम् इदम् अन्तिमाध्यायः, मध्यमषट्कस्य अन्तिमाध्यायः। तस्मात् अस्मिन् अध्याये प्रायः लक्ष्म्युपासनापेक्षया श्रीतत्त्वोपासनापेक्षया भगवदुपासनायाः आधिक्यमस्ति इति एकं। द्वितीयं तत्र प्रायः तच्च सगुणोपासनमेव इति निरूपणं। तृतीयं तत्र एवं परमात्मनः प्राप्तौ किमुच्यते सोपानानि, 4 सोपानानि निरूप्यन्ते। एवं यदि तत्र तदपि नाम तादृश साधकाः ये सन्ति, मुमुक्षवः ये सन्ति, मोक्षमिच्छन्ति ये, तेषां जीवने शीलस्य संवर्धनार्थं किं कर्तव्यम् इत्यपि कृष्णेन किञ्चित् उच्यते।
यतोहि सर्वेषाम् इदं यदि उपासनादिकं ध्यानादिकं कर्तुं न शक्यते चेत् शीलसंवर्धनेन इदम् उपायाः के इति निरूप्यन्ते यतोहि निरूपितमस्ति एवञ्च अनेन यद् उच्यते कृष्णेन आन्तं तत् परस्परं सङ्गतमेव भवति अतः सङ्गति नाम सम्बन्धः अस्ति इति उच्यते परन्तु अत्र इदानीं प्रश्नस्तु उत्पन्नः के योगवित्तमाः नाम ये सततयुक्ताः ये भक्ताः त्वां पर्युपासते ये चापि अक्षरम् अव्यक्तं तेषां के योगवित्तमाः इति अनेषु ये ध्यानयोगं कुर्वन्ति तेषु मध्येषु श्रेष्ठाः के इति प्रश्नः तत्र तदानीं अक्षरम् इति शब्दः ये चापि अक्षरम् अव्यक्तं तेषां के योगवित्तमाः इति अक्षरशब्दप्रयोगः कृतः अत्र यद्यपि अक्षरशब्दः अन्यत्रापि परमात्मन्यपि भवति अक्षरशब्दः परन्तु चित् प्रकृतिमपेक्ष्य चित् प्रकृतिः अचित् प्रकृतिः इति द्वेधा अस्ति तत्र चित् प्रकृतिं विवक्षित्वा एव अक्षरशब्दप्रयोगः कृतः इति उत्तरत्रापि अत्र लभ्यते नाम द्वाविमौ पुरुषौ लोके इत्यत्रापि अक्षरशब्देन चित्प्रकृतिः एव उच्यते यतः पुरुषशब्दसामानाधिकरण्यमस्ति इति कृत्वा अन्ये सर्वे क्षराः भवन्ति येन केनचित् प्रकारेण तेषां क्षयः अस्ति इति कृत्वा एतेषां क्षयः नास्ति इति कृत्वा चित्प्रकृतिः एव अत्र उच्यते अत्र तदानीं श्रीकृष्णेन किं समाधानं दत्तम् इत्युक्ते मय्यावेश मनोबुद्धिः मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे युक्ततमा मताः इति अत्र उपासते इति परि उप इति उपसर्गद्वयम् उक्त्वा अत्र पर्युपास अक्षरोपासनायां परि उप आसते इति उपसर्गद्वयं निविष्टम् अत्र तु उपासते इत्येव उक्तम् एवं अव्यक्तोपासनापेक्षया मदुपासकाः ये सन्ति ते एव उत्तमाः इति अतः कुतः इत्युक्ते तेव श्रद्धया परयोपेताः ते एव युक्ततमाः मताः इति अत्यन्तं श्रेष्ठाः मोक्षोपायं ये विदन्ति तेषु मध्येषु ते एव श्रेष्ठाः इति ये च अव्यक्तोपासकानां यदि इदानीं पुनः शङ्का स्यात् तदा अव्यक्तोपासकानां मोक्षः एव नास्ति चेत् श्रुतिविरोधः याति खलु तर्हि एते श्रेष्ठाः इत्युक्ते एवं जिज्ञासाद्वयं स्यात् अत्र इदानीम् अनेन यः प्रश्नः कृतः सदुपासनमेव उभय उपासनमपि सदुपासनं वा अथवा एकम् उपासनम् असदुपासनं अन्यतरं सदुपासनं परमात्मनः उपासनं सदुपासनम् अव्यक्तोपासनम् असदुपासनम् इति न उपासनाद्वयमपि सदुपासनमेव तेषु मध्येषु श्रेष्ठतरः कः इत्येव जिज्ञासा अर्जुनस्य यद्यपि अतः अत्र तस्मात् इदमपि श्रुत्या विहितमस्ति इदमुपासनं श्रियः उपासनमपि परमात्मनः उपासनमपि वेदेन विहितं तर्हि अनयोर्मध्ये एकं श्रेष्ठतरः अपरं किञ्चित् तदपेक्षया न्यूनः इति कथम् इति जिज्ञासायाम् अत्र समाधानम् उच्यते ये तु अक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्रगम् अचिन्त्यं च कूटस्थम् अचलं ध्रुवम् इत्यत्र अत्र एवं ये तादृशा के इत्युक्ते ये परमात्मनि भक्तिरस्ति येषां पूर्वं किञ्चित् कालपर्यन्तम् एतैः विष्णोः परमात्मनः उपासनमपि कृतम् अनन्तरं श्रियः उपासनम् अधिकतया क्रियते चेत् तेषां तु किम् इत्युक्ते किञ्चित् पर्युपासते इत्युक्तं नाम क्लेशोऽधिकतरस्तेषां संयमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः इत्युक्ते ते पर्युपासते इत्यस्य अयमर्थः श्रीतत्त्वं कथं पर्युपासन् नाम के पर्युपासते इत्युक्ते परमात्मनि भक्तिः अनन्तरं विष्णुपासना पूर्वकञ्च ये उपासते नाम उपासनं कुर्वन्ति
तेषां किं किम् अपेक्षते इति कर्तव्यता उच्यते। बहु इन्द्रियाणां समूहस्य निग्रहः अपेक्षते। अनन्तरं तत्र पूर्वोक्तरीत्या समबुद्धयः सर्वत्र अन्तर्यामी चिन्तनं, सर्वत्र परमात्मा वर्तते इति अनुसन्धानं, सर्वभूतेषु हित नाम सर्वभूतेषु हित दया एतत् सर्वम् अपेक्षते। अतः इति कर्तव्यता बाहुल्यमस्ति। अनन्तरं किम् इत्युक्ते तत्र यदा लक्ष्म्याः उपासनं क्रियते लक्ष्मीप्रसादद्वारा विष्णोः भक्तिः, पुनः विष्णु उपासनं कृत्वा अनन्तरम् अपरोक्षज्ञानं, तर्हि द्वारं किञ्चित् गुरुभूतं जातम्। अनन्तरं लक्ष्म्याः यदा उपासनं कर्तव्यं तदानीं बहु इन्द्रियनिग्रहः अधिकः अपेक्षते। तदर्थम् इति कर्तव्यता बाहुल्यम् अपेक्षते। तावत् नापेक्षते इति कृष्णः वदति। मम उपासने तु तदा नास्ति, अहं शीघ्रं शिफारस् इत्युक्ते इदं करोमि, अपैण्ट् नाम अथवा किम् अपेक्षते तद् ददामि इति वदति सः अग्रे गत्वा। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते इति। तत्र अव्यक्तासक्तचेतसाम् इत्युक्ते विष्णुं विना ये नाम आसक्तचित्तानां तेषां क्लेशः अधिकतरः इति। केवलं श्रियम् उपासते, पूर्वं तेषां भक्तिरस्ति, तेषाम् अधिकतरः क्लेशः कुतः इत्युक्ते तेषां तु नाम द्वारं किञ्चित् दूरम् अपेक्षते, नाम बहु दूरं द्वारं, नाम सर्वभूतहितकरत्वं सुष्ठुवाचारम् एतत् सर्वम् अपेक्षते। तद्विना देवीप्रसादः नैव भवति। परमात्मनः उपासनायां तु उपासने तु तथा तत्सर्वं नापेक्षते इति। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते इति। अत्र तु इति अस्ति खलु, तु शब्दः पूर्वस्मापेक्षया वैलक्षण्यं किञ्चित् अस्ति। मदुपासने वैलक्षण्यमस्ति। किं वैलक्षण्यम् इत्युक्ते ये नाम सर्वाणि कर्माणि प्रातः प्रभृति सायान्तं सायाति प्रातरं तथा यत्करोमि जगन्नाथ तदस्तु तव पूजनम् इति धिया ये कर्माणि कुर्वन्ति ते स्वपूजात्वेन कर्माणि परमात्माधीन कर्त्रा मया क्रियते इति चिन्तनं कुर्वन्ति, अर्पणं कुर्वन्ति। अनन्येनैव योगेन ते किं मां ध्यायन्त उपासते इति अस्ति। इत्युक्ते अनन्येनैव योगेन इत्यस्य अयमर्थः। अन्यशब्दः अत्र इदानीम् अनन्येनैव योगेन इत्यस्य अन्यः न भवति इति अनन्यः तेन योगेन इत्युक्ते अनन्येनैव योगेन। अन्यः इति शब्दस्य लक्ष्म्यादि अन्यशब्दस्य इदानीं लक्ष्म्यादि अन्यदेवतावाची सः भवति अन्यशब्दः। एवञ्च तन्निष्ठ स्वातन्त्र्य अपरिवारत्व विषयकः न भवति, विषयकं न भवति। तत् तादृशं ध्याने तद्विषयकं न भवति। इत्युक्ते अहम् अस्वतन्त्रः अथवा लक्ष्म्यादिदेवताः अस्वतन्त्राः, तत् परिवारभूताः, यत् परमात्मपरिवारभूताः इति मत्वा ये ध्यानं कुर्वन्ति सः तादृशं ध्यानम् अनन्यश्चासो योगश्च सः अनन्ययोगः सः। एवञ्च अनन्येन योगेन इति तत् सामानाधिकरणनिर्देशः कृतः। अनन्येनैव योगेन मां ध्यायन्त उपासते इति। एवञ्च परमात्मनः उपासनं पश्यतु, एवं द्वयमस्ति। पूर्वं केवललक्ष्म्याः उपासनं कुर्वन्ति, लक्ष्म्याः उपासनं पूर्वभाविता विष्णु उपासनं कुर्वन्ति, विष्णोः भक्तिरपि अस्ति, परन्तु केवलं लक्ष्म्याः उपासनं कुर्वन्ति। तेषां तु अधिकतरक्लेशः इत्युक्ते तत् इतिकर्तव्यता सम्पादने क्लेशः अस्ति इति। अनन्तरं ये मन्मात्रं यदा ध्यानं कुर्वन्ति इति एकः पक्षः भाष्ये उक्तः अभिप्रायः। तात्पर्ये उक्तः मम उपासनं नाम केवलं मम मात्र उपासनं नास्ति। उद्भद्भासुस्वमाभासः चिदानन्दैकदेहवान् चक्रशङ्खगदा धरोद्धेयोमीश्वर लक्ष्मीधराभ्याम् आश्लिष्टः स्वमूर्तिगणमध्यगः ब्रह्मवायुशिवाहिषे विपैशक्रादिकैः सेव्यमानः अधिकं भक्त्या एवं दृष्ट्या उपासनं नाम सर्वेपि सेवन्ते इति रीत्या यदि उपासनं भवति चेत् सापि तुष्टिः पराङ्गतिम् इति अस्ति। लक्ष्म्या सहिताध्यातः सापि तुष्टिं पराङ्गतिः इति लक्ष्म्याः अपि प्रसादो भवति युगपत्, परमात्मनः अपि प्रसादो भवति इति कृत्वा तेषां शीघ्रतरम् अत्यन्तं शीघ्रं मोक्षः लभ्यते इति अत्र सौकर्यमस्ति, नाम आनुकूल्यमस्ति इति अत्र उच्यते।
तत् उत्तरत्र लिङ्गमपि दृश्यते तेषाम् अहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् अत्र इदं लिङ्ग उत्तरत्र तदेव उच्यते पूर्वं तु विलम्बेन मोक्षः अत्र तु न चिरात् मम उपासने तु तत्र कालदैर्घ्यं नास्ति श्रमः नास्ति तावान् श्रमः नास्ति इति शीघ्रमहं उद्धरणं करोमि इति वदति अतः द्वयोरपि अचिरात् भवति इति ततः अतः एव नाम इत्युक्ते शीघ्रं तस्य उपासनस्य नाम अचिरेण मुक्तिहेतुत्वात् भगवदुपासनमेव अधिकम् इति उक्तं भवति विष्णुना सहिताध्याता सापि तुष्टि परां व्रजेत् इति तर्हि भगवदुपास्तेः एव उत्तमत्वं तदेव कर्तव्यं यदि एतत् कर्तुं न शक्यते चेत् तर्हि अन्यत् किमपि तूष्णीं दातव्यमिति न कर्मान्तराणि उपायान्तराणि विहितानि अस्ति इदं कर्तुं न शक्यते तादृशं सामर्थ्यं नास्ति चेत् तर्हि मयि एव मन आधत्स्व मयि बुद्धिं निवेशय इत्युक्ते मयि एव मन आधत्स्व इत्यस्य अयमभिप्रायः मम उपासनं कुरु इति तस्य अलाभे बुद्धिं निवेशय इति अस्ति बुद्धिं निवेशय इत्यस्य अर्थः मद्विषये ज्ञानं सम्पादयतु इत्यर्थः इत्युक्ते उपासनं शास्त्रार्थविमर्शनं निरन्तरं करोतु तदानीं तदपेक्षया किञ्चित् न्यूनं निरन्तरं पठनं शास्त्रविमर्शनं कर्तुं शक्यते नाम यदि ध्यानं कर्तुम् अखण्ड ध्यानं कर्तुं न शक्यते चेत् ज्ञानसम्पादनं करोतु बुद्धिं निवेशय अनन्तरं अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः माम् इच्छाप्तुं धनञ्जय एवं रीत्या शास्त्रद्वारा ज्ञानसम्पादनं कर्तुं मम सामर्थ्यं नास्ति चेत् तर्हि अभ्यासयोगेन ततः माम् आप्तुम् इच्छाप्तुं धनञ्जय इत्युक्ते अत्र अभ्यासयोगः इत्यस्य कः अर्थः इत्युक्ते पुनः पुनः प्रत्याहारेण भगवन् मनस्समाधानरूपं रूपः अभ्यासः एतत् कर्तुं नैव शक्यते इन्द्रियाणि अनेकत्र गच्छन्ति नाम ज्ञानसम्पादने क्लेशो भवति चेत् तर्हि इन्द्रियाणां निग्रहः सम्पादनीयः इन्द्रियनिग्रहार्थं यत्नः कर्तव्यः इति अयं तृतीयं सोपानं प्रथमं सोपानं ध्यानाभावे ज्ञानसम्पादनाभावे अभ्यासः इति अभ्यासेऽपि असमर्थः चेत् मत्कर्म परमो भव तर्हि इतः परम् इन्द्रियाणां निग्रहः कर्तुं न शक्यते मया चेत् तर्हि मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि निष्कामतया कर्म निष्कामकर्म द्वितीय अध्याये उक्तं यदस्ति परमात्मना प्रीति निष्काम इत्युक्ते अत्र एतेषाम् अस्माकं भाष्यरीत्या तु परमात्मना प्रीत्युद्देशेन कर्मकरणं निरन्तरं कर्तव्यम् इति तदपि न शक्यते परमात्मना प्रीत्युद्देशेन यतोहि अन्य देवतान्तरेषु मम प्रीतिः अधिका अस्ति चेत् तर्हि अत एतदपि अशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् इति इत्युक्ते तदपि कर्तुं न शक्यते चेत् तर्हि देवतान्तरोद्देशेन कर्म कर्तव्यम् अन्ते तु कृष्णार्पणमिति उक्त्वा समापनं कर्तव्यम् इति तर्हि किं जातं प्रथमतः ध्यानम् अनन्तरं ज्ञानसम्पादनम् अभ्यासः निष्कामकर्मकरणे एव देवतान्तरोद्देशेन क्रियते चेदपि तदेव अन्ते परमात्मनि समर्पणम् उत्तरत्र श्लोके किञ्चित् विपरीतक्रमेण उच्यते तत्र किञ्चित् किमर्थं तथा उक्तम् इत्युक्ते तत्र स्वारस्यमस्ति किञ्चित् श्रेयो हि ज्ञानम् अभ्यासात् ज्ञानं ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरं तदेव यत् पूर्वमुक्तं तदेव वक्तव्यं कर्मफलत्यागः इति मध्ये एकः नूतनः आगतः तत्पूर्वम् आसीत् पूर्वम् एतत् सोपानचतुष्टयमेव आसीत् इदानीं कर्मफलत्यागः इति एकः आगतः तत् किमर्थम् इत्युक्ते ध्याने द्वैविध्यमस्ति एकं सकामध्यानम् अपरं निष्कामध्यानम् इति नाम किञ्चित् कामनां नाम
विषयपदार्थम् अपेक्ष्य अस्माभिः ध्यानं यदि अनुष्ठीयते चेत् सकामध्यानं। निष्कामध्यानम् इत्युक्ते परमात्मनः प्रीतिमपेक्षैव यदि ध्यानं क्रियते तत् निष्कामध्यानम् इति उच्यते। एवञ्च अनयोर्मध्ये तारतम्यमस्ति। सकामध्यानापेक्षया निष्कामध्यानम् उत्कृष्टं भवति इति। तदर्थम् अभ्यासापेक्षया ज्ञानं श्रेष्ठं, ज्ञानसम्पादनापेक्षया ध्यानं श्रेष्ठं। श्रेयः ज्ञानम् अभ्यासात्, ज्ञानात् ध्यानं श्रेष्ठम् इत्यत्र तत्र सकामध्यानं श्रेष्ठं परन्तु इत्येव अर्थः। न तु ध्यानमिति साधारण्येन निर्देशः कृतः, सकामध्यानं श्रेष्ठमिति। सकामध्यानापेक्षया कर्मफलत्यागः श्रेयः। कर्मफलत्यागो नाम ध्यानं नाम निष्कामध्यानं। कर्मफलत्यागो नाम निष्कामध्यानम् इत्यर्थः। यथा तत्र कर्मणः फला नाम किञ्चित् लौकिकं फलं नापेक्षते, परमात्मनः प्रीतिस्तु अपेक्षते एव। अस्माकं निष्कामकर्म इत्युक्ते कामना सामान्यरहितं कर्म इति न, परमात्मनः प्रीतिमात्रं यदि अपेक्ष्य यदि कर्म अनुष्ठीयते तर्हि निष्कामं कर्म, तदतिरिक्तफलम् उद्दिश्य यदि क्रियते सकामकर्म इति व्यवहारः। तस्मात् तादृशं कर्म यदि अनुष्ठीयते चेत् तर्हि इदम् उत्कृष्टं भवति इति। एतदपेक्षया निष्कामध्यानापेक्षयापि उत्कृष्टम् अपरोक्षज्ञानम्। अपरोक्षज्ञानापेक्षया अनन्तरं मुक्तिः तत्तु अस्ति एव। एवम् अत्र तस्य एतत् निरूपणं सोपानानि निरूपितानि। अत्र प्रायः इदं निष्कामध्यानस्य दृष्टान्तः अपि महाभारते क्वचित् कुत्र इत्युक्ते इदं काचित् कथा अस्ति। तत्र बहुकालं यावत् देवी उपासनं करोति तदानीं सा देवी प्रत्यक्षो भूत्वा किम् अपेक्षते इति पृच्छति। तदा ऋषि निराकरोति सर्वं। मम तु अपेक्षा तु परमात्मनि भक्तिरपेक्षते इति सः ऋषिः वदति। अन्यत् किमपि मास्तु, मम भक्तिरेव अपेक्षते इति। अतः विघ्नं विना मम तपः अग्रे भवेत्, तदर्थं तव अनुग्रहः अपेक्षते इति वदति। निर्विघ्नं करोति। तदा विक्षाकुराजः तत्र आगच्छति, बहु पृच्छति। वो किञ्चित् किमपि यथा क्षत्रियाणाम् एका आशा भवति सर्वत्र, ये ऋषयः सन्ति क्षत्रिय नाम राजद्वारा किञ्चित् स्वीकर्तव्यम् इति तेषाम् आशा। अतः मया मत्सकाशात् किञ्चित् स्वीकुरु, ददामि अहम् इति क्षत्रियाः खलु ते, तेषाम् इच्छा अस्ति। परन्तु मम किमपि मास्तु इति सः वदति। मम मास्तु, किमपि मास्तु इति। तदानीम् इक्ष्वाकुराजः किञ्चित् सङ्कोचः भवति। तदा अनन्तरं सः वदति, भवानेव किञ्चित् ददातु, अस्मिन् जीवने समग्रं यत् कृतं फलं, तपसा यत् प्राप्तं फलं तत् किञ्चित् मम कृते दीयताम् इति। सर्वं किञ्चित् दीयताम् इति। परन्तु इदम् अस्माभिः आलोचयितुमेव न शक्यते। समग्रजीवने यत् अनुष्ठानं कृतं, यच्च ध्यानं कृतं, तस्य फलं दीयताम् इति पृच्छति। तदा पूर्वं सः उक्तम्, अर्धं ददामि किञ्चित् इति। किञ्चित् अर्धं ददामि, अनन्तरं झटिति उक्तवान्, सम्पूर्णं ददामि इति। सम्पूर्णं फलं ददामि तव कृते। बहु त्यागः, अत्यन्तं त्यागः। परन्तु इदानीं राज्ञः भयं जातं। नाम तेन किमर्थम् अनुष्ठितं, तस्य तपसा फलं किम् इति अज्ञात्वा स्वीकर्तुं शक्यते वा? तादृशं फलं चेत्, दुष्टं फलं चेत्, अतः विचार्य खलु स्वीकर्तव्यं। तत् फलं किमिति न ज्ञायते तेन। पूर्वं पृष्टं यत् भवतु इति। तदानीं तेन पृष्टं, किमर्थम् इदम् अनुष्ठानं कृतं, किं कस्य फलं, मम न ज्ञायते इति उक्तवान् सः। अय्य, फलविषये जिज्ञासां विनैव अनुष्ठानं कृतम्। एवं
विना फलं विनैव फलज्ञानं विनैव केवलम् ईश्वरप्रीत्युद्देशेन कर्मानुष्ठानं नाम ध्यानं तेन आचरितं। तदानीं अनेनापि इक्ष्वाकुना इदं मास्तु तव दानं फलदानं मास्तु अहम् एवमेव गच्छामि इति उक्तवान्। एवञ्च एतदुभयम् इदानीं तादृशं फलं स्वीकर्तुमयम् अयं बिभेति, दातुमपि सः न बिभेति, दातुमपि उद्युक्तः, अयं स्वीकर्तुमपि भीतः इति उभयमपि अस्माकं किञ्चित् अत्र फलज्ञानं विना फलोद्देश नाम फल इच्छां विना कर्मानुष्ठानं तादृशफलस्वीकारेपि किञ्चित् अनेन किञ्चित् नाम द्वयोः यः व्यवहारः अस्ति तस्य परिहारार्थं देवताः एव समुपागताः। एतत् महाभारतस्य जापकोपाख्याने इयं कथा दृश्यते। अतः तादृशस्थितौ गन्तुं नाम सोपानानि अनेकानि सन्ति। तत्र साधकेषु झटिति निष्कामकर्माचरणम् इति एकम् अपेक्षते एव। द्वितीयं वैराग्यं विरक्तिः अपेक्षते। विषयेषु अतीव आसक्तिः अस्ति चेत् एतत् सर्वं कर्तुं नैव शक्यते। अनन्तरं प्रयत्नः अभ्यासः, एतत् तृतीयम् अपेक्षते। तत्र यदि आत्मनि सद्गुणानां विकासः यदि भवति चेत् परमात्मनः साक्षात्कारे किञ्चित् आनुकूल्यं भवति, किञ्चित् तदेव अनुकूलं भवति, अन्यत् प्रतिकूलमेव। कुतः इत्युक्ते तत्र अस्माकं भाष्यरीत्या तु ये मुमुक्षवः ये च मोक्षे नाम मुक्ताः भवन्ति ते सर्वेपि सद्गुणाः एव। सद्गुणाः एव इत्युक्ते गुणरूपिणः एव भवन्ति ते सर्वेपि। अतः कदाचित् इदानीं तर्हि बन्धवेलायां संसारवेलायां तु तेषाम् अज्ञानेन आवृतत्वात् तत्र स्वाभाविकं यत् चैतन्यमस्ति तस्य आविष्कृतिः न भवति। आविष्कारः भवति चेत् तर्हि सा एव मुक्तिः इति उच्यते। तस्मात् मूलभूतसद्गुणानाम् अभिव्यक्त्यर्थम् अस्माकं प्रवृत्तिरपि तदनुकूला एव स्यात्। तद्विरुद्धा यदि स्यात् तर्हि मूलभूतगुणानाम् अभिव्यक्तिः नैव सम्भवति। अतः आत्मनः स्वाभाविकगुणाः ये सन्ति सत्यं ज्ञानं दया त्यागः एतत् सर्वं अस्माकं जीवने यदि तेषां मेलनं यदि स्यात् तर्हि तद्विरोधी प्रवृत्तेः नाम दूरीकरणं भवति। तावन्मात्रं न इतोपि यदि तेषां नाम तद्विरोधी नाम इत्युक्ते असत्यं क्रौर्यं हिंसा वञ्चनम् इत्यादि दुर्गुणानां यदि तत्र अन्तःकरणेषु स्थितिः स्यात् तर्हि आत्मनः इतोपि किमिति अन्तःकरणस्य मलिनत्वात् तादृश आत्मनः आविष्कारार्थं प्रतिबन्धः एव भवति इति। अतः एतत् इत्युक्ते लौकिकजीवनम् अस्माकं तत्र नीति नाम शीलसम्पन्नः स्यात्, अत्यन्तं सद्गुणानां तत्र सद्गुणमयः स्यात् व्यवहारः। अतः तत्र 12 अध्याये अद्वेषः मैत्री करुणा निर्ममता निरहङ्कारः सहना अलम्बुद्धिः एते सर्वेपि गुणाः भवेयुः इति। अतः कः भक्तः इति पृष्टे एते गुणाः यत्र वर्तन्ते सः भक्तः इत्येव वक्तुं शक्यते। भक्तस्य पुनः एतत् सर्वं छिन्नम् इत्यादिकं शिखा छिन्नं वस्त्रम् एतत् सर्वं नैव गमकं। ज्ञापकं किम् इत्युक्ते कः भक्तः परमात्मभक्तः इत्युक्ते एते गुणाः यत्र सन्ति सः भक्तः, ईश्वरभक्तः राष्ट्रभक्तो वा भक्तः सः भवितुमर्हति, तादृश एव भक्तः। एतद्विरुद्धः यदि स्यात् सः न भक्तः, सः अन्यः एव भवति इति। अतः सः एव अतएव एतैरुक्तं प्रियः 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 इति, अयं प्रियः इत्युक्ते। अतः अर्जुनः विषयेपि ज्ञानीतु आत्मैवमेमतम् इत्यपि उक्तम्। अर्जुनविषये प्रियः इत्यपि उक्तं। तस्मात् सः ज्ञानी अपि भवितुमर्हति। कुतः सः ज्ञानी इत्युक्ते एते सर्वे एतादृशाः गुणाः तत्र वर्तन्ते इति। तस्मात् भक्तेषु गुणानां सन्निधिः अपेक्षते, तस्मादेव सः भक्तो भवति। भक्तत्वे तु इदं सर्वं सम्भवति इति। अतः अस्मिन् अध्याये
अन्तिमतया एतत् सर्वमस्ति, त्यागः अस्ति, सर्वमस्ति चेदपि एकं नास्ति चेत् इत्युक्ते अन्तिमं सा वदन्ति किमित्युक्ते अन्ये सर्वेपि गुणाः सन्ति, परन्तु यदि स्तुतिः क्रियते, निन्दनं क्रियते चेत् तर्हि यदि सः तस्य विकारः भवति, स्तुतिः क्रियते चेत् मुखं विकसति, निन्दनं क्रियते चेत् मुखं किञ्चित् कुब्जं भवति चेत् सः तेषां तु तादृशः व्यक्तिः अत्यन्तं विरलः इति कृष्णः वदति तत्र। अतः सर्वसङ्गपरित्यागिनः ये सन्ति, बहु समाजसेवां कुर्वन्ति, सभायाम् आगत्य स्तुतिः क्रियते चेत् तेषां मुखं विकसति खलु। अतः सर्वं मास्तु इति, फलं मास्तु मे इति उक्त्वा एव कार्यं कुर्वन्ति, कृत्वा अत्र तेषां स्तोत्रं क्रियते चेत् तेषां तु मुखं विकसति। अतः तदपि तत्र तथा सेवां कृत्वापि ईश्वरप्रेरणया ईश्वरप्रीत्यर्थं सर्वसमाजसेवां करोमि इति सङ्कल्पं कृत्वा अत्र प्रशंसनं क्रियते चेत्, निन्दनं क्रियते चेत् तेषां किञ्चिदपि तत्र मुखे विकासो वा अथवा म्लानता वा न दृश्यते चेत् ते अत्यन्तम् उत्कृष्टाः इति। ये तु धर्म्यामृतम् इदं यथोक्तं पर्युपासते इति। अत एव तत्र पर्युपासते उपासते इति शब्द तदेव लक्ष्म्याः उपासनं यदि क्रियते चेत् तर्हि उपासते इति उक्तं, पर्युपासते इत्युक्तं, मां तु उपासते इति, तत्रैव लाघवमस्ति। नाम तदेव उक्तम्, उपासते इति पर्युपासते इति शब्दभेदः अनेन कृतः। तत्र स्वारस्यं किम् इत्युक्ते पर्युपासनं नाम क्लिष्टोपासनम्, उपासनं नाम किञ्चिदिव न्यूनम् उपासनम्, अत्र क्लेशो नास्ति इति। तस्मात् अस्मिन् अध्याये मिलित्वा ये नाम मम उपासनं परमात्मनः उपासनमेव मोक्षस्य हेतुः, तत्र सोपानानां निरूपणं, तत्र साधकेषु अवश्यं नाम अस्माकं जीवने सम्पादनीयाः के गुणाः, त्याज्याः अनुपादेयाः के गुणाः, उपादेयाः ग्राह्याः के गुणाः इत्येतत् सर्वं निरूपितमस्ति। एतत् निरूपणं कृत्वा समापयामि। हरे नमः। श्रीगुरुभ्यो नमः. இப்போ க்ஷேத்ரஜ்ய யோகம்ன்ற 13வது அத்தியாயத்தை பார்க்குறோம். இதில் 34 ஸ்லோகங்கள் இருக்கு. ஆக அதை விட போன அத்தியாயத்தில் சொன்னதை விட இன்னமும் சுருக்கமாக சொல்ல வேண்டியிருக்கு. அதுவும் இல்லாமல் இந்த அத்தியாயத்தில் சொல்கிறதுல ஒரு கஷ்டம் இருக்குது. இதில் என்ன கஷ்டம் அப்படின்னா பாஷ்யம் கொஞ்சம் விஸ்தாரமாக இருக்குது. இதில்